सामवेद उपाकर्म उत्सर्जन तर्पणम् संकल्पः शुक्लां वरदनं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भूर्भुवस्वरों ममोपात्त समस्तदुरित क्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं प्रोष्ठपद्यां हस्तर्क्ष्ये देवर्षिपितृप्रीत्यर्थं देवर्षिपितृतर्पणं करिष्ये। देवदर्पणम् उपवीति अग्निस्तृप्यतु ब्रह्मा तृप्यतु सोमस्तृप्यतु शिवस्तृप्यतु प्रजापतिस्तृप्यतु सविता तृप्यतु इंद्रस्तृप्यतु बृहस्पतिस्तृप्यतु त्वष्टा तृप्यतु विष्णुस्तृप्यतु यमस्तृप्यतु वायुस्तृप्यतु आदित्यस्तृप्यतु चन्द्रमास्तृप्यतु नक्षत्राणि तृप्यन्तु सह देवताभिर्वसवस्तृप्यन्तु रुद्रास्तृप्यन्तु आदित्यास्तृप्यन्तु भृगवस्तृप्यन्तु अंगिरसस्तृप्यन्तु साध्यास्तृप्यन्तु मरुतस्तृप्यन्तु विश्वे देवास्तृप्यन्तु सर्वे देवास्तृप्यतु वाक्च तृप्यतु मनश्च तृप्यतु आपश्च तृप्यन्तु ओषधयश्च तृप्यन्तु इन्द्राग्नि तृप्येतां धाता तृप्यतु अर्यमा तृप्यतु सार्धमासास्तृप्यन्तु ऋतवस्तृप्यन्तु दितिस्तृप्यतु अदितिस्तृप्यतु इन्द्राणि तृप्यतु उमा तृप्यतु श्रीश्च तृप्यतु सर्वाश्च देवपत्न्यस्तृप्यन्तु रुद्रस्तृप्यतु स्कन्दविशाखौ तृप्येतां विश्वकर्मा तृप्यतु दर्शश्च तृप्यतु पौर्णमासश्च तृप्यतु चातुर्वेद्यं तृप्यतु चातुर्हौत्रं तृप्यतु वैहारिका तृप्यन्तु पाकयज्ञास्तृप्यन्तु स्थावरजङ्गमे तृप्येतां पर्वताशिशस्तृप्यन्तु भव्यस्तृप्यतु नद्यस्तृप्यन्तु समुद्रस्तृप्यतु अपाम्पतिस्तृप्यतु यजमाना ये देवास्त्वीकादशकास्त्रयश्च त्रिंशश्च त्रयश्च त्रीणि च शतास्त्रयश्च त्रीणि च सहस्रास्तृप्यन्तु द्विपवित्र्या देवास्तृप्यन्ताम् एकपवित्र्या देवा मनुष्यप्रभृतयस्तृप्यन्तु सङ्कर्षणवासुदेवौ तृप्येतां धन्वन्तरिस्तृप्यतु साधुकास्तृप्यतु साधुकारस्तृप्यतु उदरवैश्रवण पूर्णभद्र माणिभद्रास्तृप्यन्तु यातुधानास्तृप्यन्तु यक्षास्तृप्यन्तु रक्षांसि तृप्यन्तु इतरगणास्तृप्यन्तु त्रैगुण्यं तृप्यतु नामाख्यातोपसर्गनिपातास्तृप्यन्तु देवर्षयस्तृप्यन्तु महाव्याहृतयस्तृप्यन्तु सावित्री तृप्यतु ऋतस्तृप्यन्तु यजूंषि तृप्यन्तु सामानि तृप्यन्तु काण्डानि तृप्यन्तु येषां दैवतानि तृप्यन्तु प्रायश्चित्तानि तृप्यन्तु शुक्रियोपनिषदस्तृप्यन्तु शोकी तृप्यतु शुकस्तृप्यतु साकल्यस्तृप्यतु पाञ्चालतृप्यतु ऋचाभिस्तृप्यतु ऋषितर्पणं निवीति व्यासस्तृप्यतु पाराशर्यस्तृप्यतु ताण्डी तृप्यतु कुकी तृप्यतु कौशिकी तृप्यतु बडबा तृप्यतु प्रातिथेयी तृप्यतु मैत्रायणी तृप्यतु दाक्षायणी तृप्यतु सर्वाचार्यास्तृप्यन्तु कुलाचार्यास्तृप्यन्तु गुरुकुलवासिनस्तृप्यन्तु कन्या तृप्यतु ब्रह्मचारी तृप्यतु आत्मार्थी तृप्यतु याज्ञवल्क्यस्तृप्यतु राणायनीस्तृप्यतु सात्यमुग्रिस्तृप्यतु दूर्वासास्तृप्यतु भागुरीस्तृप्यतु गौरुण्डीस्तृप्यतु गौलुगुलवीस्तृप्यतु भगवानौपमन्यवस्तृप्यतु दारालस्तृप्यतु गार्गी सावर्णिस्तृप्यतु
वर्षगण्यश्च तृप्यतु कुतुमिश्च तृप्यतु सालिहोत्रश्च तृप्यतु जैमिनिश्च तृप्यतु त्रयोदश इत्येते सामगाचार्याः स्वस्ति कुर्वन्तु तर्पिताः स्वस्ति कुर्वन्तु तर्पिताः षटिस्तृप्यतु भाल्लविस्तृप्यतु कालभविस्तृप्यतु ताण्ड्यस्तृप्यतु वृक्षतृप्यतु वृषाणकश्च तृप्यतु रुरुकिश्च तृप्यतु अगस्त्यस्तृप्यतु अंवट्कशिरास्तृप्यतु कुहुश्च तृप्यतु दश इत्येते प्रवचनकर्तारः स्वस्ति कुर्वन्तु तर्पिताः स्वस्ति कुर्वन्तु तर्पिताः देवतर्पणम् उपवीति अग्निस्तृप्यतु ब्रह्मा तृप्यतु देवास्तृप्यन्तु वेदास्तृप्यन्तु ओङ्कारस्तृप्यन्तु सावित्री तृप्यतु यज्ञास्तृप्यन्तु द्यावा पृथिवी तृप्येताम् अहोरात्राणि तृप्यन्तु संख्यास्तृप्यन्तु समुद्रास्तृप्यन्तु क्षेत्रौषधी वनस्पतयस्तृप्यन्तु गन्धर्वास्तृप्यन्तु अप्सरसस्तृप्यन्तु नागास्तृप्यन्तु यक्षास्तृप्यन्तु रक्षांसि स्तृप्यन्तु इतरगणास्तृप्यन्तु भूतांश्चैवानुमन्यन्ताम् ऋषितर्पणं निवीति सुमन्तुस्तृप्यतु जैमिनिस्तृप्यतु विश्वामित्रस्तृप्यतु वसिष्ठस्तृप्यतु पराशरस्तृप्यतु जानन्तुस्तृप्यतु बाहवस्तृप्यतु गौतमस्तृप्यतु शाकल्यस्तृप्यतु बाभ्रव्यस्तृप्यतु माण्डव्यः तृप्यतु बडवा तृप्यतु प्रातिथेयी तृप्यतु मैत्रायणी तृप्यतु दाक्षायणी तृप्यतु ये चान्ये आचार्याः तेभ्यश्च स्वधेति तेभ्यश्च स्वधेति देवतर्पणम् उपवीति नमो ब्रह्मणे तृप्तिरस्तु नमो ब्राह्मणेभ्यः तृप्तिरस्तु नम आचार्येभ्यस्तृप्तिरस्तु नम ऋषिभ्यस्तृप्तिरस्तु नमो देवेभ्यस्तृप्तिरस्तु नमो वेदेभ्यस्तृप्तिरस्तु नमो वायवे च तृप्तिरस्तु नमो मृत्यवे च तृप्तिरस्तु नमो विष्णवे च तृप्तिरस्तु नमो वैश्रवणाय च तृप्तिरस्तु ऋषितर्पणं निवीति सर्वदत्ताद् गार्ग्यादुपजायत तस्मै नमस्तृप्तिरस्तु सर्वदत्तो गार्ग्यः रुद्रभूतेर्रुद्राह्यायणादुपजायत तस्मै नमः तृप्तिरस्तु रुद्रभूतिर्रुद्राह्यायणः त्रातादैषुमतादुपजायत तस्मै नमः तृप्तिरस्तु त्रात ऐषुमतः निगणात् पार्णवल्केरुपजायत तस्मै नमः तृप्तिरस्तु निगणः पार्णवल्किः गिरिशर्मणः काण्डे वृद्धिरुपजायत तस्मै नमस्तृप्तिरस्तु गिरिशर्मा काण्डवृद्धिः ब्रह्मवृद्धिश्छन्दोगमाहकेरुपजायत तस्मै नमस्तृप्तिरस्तु ब्रह्मवृद्धिश्छन्दोगमाहकिः मित्रवर्चसः स्थैरकायनादुपजायत तस्मै नमस्तृप्तिरस्तु मित्रवर्चाः स्थैरकायनः सुप्रतीता दौलन्द्यादुपजायत तस्मै नमस्तृप्तिरस्तु सुप्रतीता औलिन्द्यः बृहस्पतिगुप्ताच्छायस्थैरुपजायत तस्मै नमस्तृप्तिरस्तु बृहस्पतिगुप्तः सायस्थिः भवत्रादाच्छायस्थैरुपजायत तस्मै नमस्तृप्तिरस्तु भवत्रातः सायस्थिः कुस्तुकाच्छार्कराक्षादुपजायत तस्मै नमस्तृप्तिरस्तु कुस्तुकः शार्कराक्षः श्रवणादत्तात् कौहलादुपजायत तस्मै नमस्तृप्तिरस्तु श्रवणादत्तः कौहलः सुशारदाच्छालङ्कायनादुपजायत तस्मै नमस्तृप्तिरस्तु सुशारदः सालङ्कायनः ऊर्जयत औपमन्यवादुपजायत तस्मै नमस्तृप्तिरस्तु ऊर्जयन्नौपमन्यवः भानुमत औपमन्यवादुपजायत तस्मै नमस्तृप्तिरस्तु भानुमानौपमन्यवः आनन्दजाच्चान्दनायादुपजायत तस्मै नमस्तृप्तिरस्तु आनन्दज चान्दनायनः शाम्बाश्चार्कराक्षादुपजायत तस्मै नमस्तृप्तिरस्तु शाम्बः शार्कराक्षः काम्बोजाचौपमन्यवादुपजायत तस्मै नमस्तृप्तिरस्तु
काम्बोजश्चौपमन्यवः मद्रकाराच्छौङ्गायनेरुपजायत तस्मै नमस्तृप्तिरस्तु मद्रकारः शौङ्गायनिः स्वातिरौष्ट्राक्षेरुपजायत तस्मै नमः तृप्तिरस्तु स्वातिरौष्ट्राक्षिः शुश्रवसो वार्षकन्यादुपजायत तस्मै नमः तृप्तिरस्तु शुश्रवा वार्षकन्यः प्रातरह्नाद् कौहलादुपजायत तस्मै नमः तृप्तिरस्तु प्रातरह्नः कौहलः केतुर्वाज्यादुपजायत तस्मै नमः तृप्तिरस्तु केतुर्वाज्यः मित्रबिन्दाद् कौहलादुपजायत तस्मै नमः तृप्तिरस्तु मित्रबिन्दः कौहलः सुनीतात् कापटवादुपजायत तस्मै नमः तृप्तिरस्तु सुनीतः कापटवः सुते मनसः साण्डिल्यायनादुपजायत तस्मै नमः तृप्तिरस्तु सुते मनाः साण्डिल्यायनः अंशोर्धानञ्जय्यादुपजायत तस्मै नमस्तृप्तिरस्तु अंशुर्धानञ्जय्यः अमावास्याद् साण्डिल्यायनादुपजायत तस्मै नमस्तृप्तिरस्तु अमावास्यः साण्डिल्यायनः राधाच्च गौतमादुपजायत तस्मै नमस्तृप्तिरस्तु अतः परं द्विरावृत्तिः राधो गौतमः गातुर्गौतमाद् पितुरुपजायत तस्मै नमः तृप्तिरस्तु गाता गौतमः संवर्गजितो लामकायनाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु संवर्गजिल्लामकायनः शाकदासाद् भाडितायनाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु शाकदासो भाडितायनः विचक्षणाद् ताण्ड्याद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु विचक्षणस्ताण्ड्यः गर्दभिमुखात् छाण्डिल्यायनाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु गर्दभिमुखः साण्डिल्यायनः उदरसाण्डिल्याद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु उदरसाण्डिल्यः अतिधन्मनः शौनकाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु अतिधन्मा शौनकः मशकाच्च गार्ग्यादुपजायत तस्मै नमस्तृप्तिरस्तु मशको गार्ग्यः स्थिरकगार्ग्याद् पितुरुपजायत तस्मै नमः तृप्तिरस्तु स्थिरको गार्ग्यः वसिष्ठाद् चैकितानेयात् उपजायत तस्मै नमः तृप्तिरस्तु वसिष्ठश्चैकितानेयः वसिष्ठादारैहण्याद् राजन्यादुपजायत तस्मै नमस्तृप्तिरस्तु वसिष्ठ आरैहन्यो राजन्यः सुमन्त्राद् बाभ्रवाद् गौतमादुपजायत तस्मै नमः तृप्तिरस्तु सुमन्द्रो बाभ्रवो गौतमः शूषाद् वाह्नेयाद् भारद्वाजादुपजायत तस्मै नमः तृप्तिरस्तु शूषो वाह्नेयो भारद्वाजः अरालाद्दार्तेयाद् शौनकादुपजायत तस्मै नमस्तृप्तिरस्तु अरालोदार्तेयः शौनकः धृतेन्द्रैन्द्रोदात् शौनकाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु धृतिरैन्द्रोतः शौनकः वृषशुष्णात् वातावतात् उपजायत तस्मै नमस्तृप्तिरस्तु वृषशुष्णो वातावतः निकोथकाद् भायजात्याद् उपजायत तस्मै नमस्तृप्तिरस्तु निकोथको भायजात्यः प्रतिथेर्देवतरथादुपजायत तस्मै नमस्तृप्तिरस्तु प्रातिथिर्देवतरथः देवतरसः शावसायनाद् पितुरुपजायत तस्मै नमस्तृप्तिरस्तु देवतराः शावसायनः शवसः पितुरेवोपजायत तस्मै नमः
नमः तृप्तिरस्तु तृप्तिरस्तु शवाः अग्निमुख अग्निभुवः काश्यपादुपजायत तस्मै नमस्तृप्तिरस्तु तृप्तिरस्तु अग्निभूः काश्यपः इंद्रभुवः काश्यपादुपजायत तस्मै नमस्तृप्तिरस्तु तृप्तिरस्तु इंद्रभूः काश्यपः मित्रभुवः काश्यपादुपजायत तस्मै नमः तृप्तिरस्तु तृप्तिरस्तु मित्रभूः काश्यपः विभण्डकाद् काश्यपाद् पितरुपजायत तस्मै नमस्तृप्तिरस्तु तृप्तिरस्तु विभण्डकः काश्यपः ऋष्यशृङ्गाद् काश्यपाद् पितरुपजायत तस्मै नमस्तृप्तिरस्तु तृप्तिरस्तु ऋष्यशृङ्गः काश्यपः कश्यपात् पितुरेवोपजायत तस्मै नमस्तृप्तिरस्तु तृप्तिरस्तु कश्यपः अग्निरुपजायत तस्मै नमस्तृप्तिरस्तु देवदर्पणम् उपवीति अग्निरिन्द्रादुपजायत तस्मै नमस्तृप्तिरस्तु इंद्रो वायोरुपजायत तस्मै नमस्तृप्तिरस्तु वायुर्मृत्योरुपजायत तस्मै नमस्तृप्तिरस्तु मृत्युः प्रजापतेरुपजायत तस्मै नमस्तृप्तिरस्तु प्रजापतिर्ब्रह्मणा उपजायत तस्मै नमस्तृप्तिरस्तु ब्रह्मा स्वयंभूः तस्मै नमस्तृप्तिरस्तु तस्मै नमस्तस्मै नमः आचार्येभ्यो नमस्कृत्वा अथ वंशस्थः कीर्तये वंशस्य कीर्तयेत् सुधा पूर्वेषां भवति नेतायोर्दीर्घमश्नुते इत्युक्त्वा अनुक्रमेद् वंशमा ब्रह्मणः नयन् ऋषितर्पणं निवीति अर्यमभूतेः कालभवात् उपजायत तस्मै नमस्तृप्तिरस्तु अर्यमभूतिः कालभवः भद्रशर्मणः कौशिकादुपजायत तस्मै नमस्तृप्तिरस्तु भद्रशर्मा कौशिकः पुष्येशस औदव्रजेरुपजायत तस्मै नमस्तृप्तिरस्तु पुष्येश औदव्रजिः शङ्कराद् गौतमादुपजायत तस्मै नमः तृप्तिरस्तु शङ्करो गौतमः अर्यमराधाच्च गोभिलाजुपजायत तस्मै नमः तृप्तिरस्तु अर्यमराधो गोभिलः पूषमित्राद् गोभिलादुपजायत तस्मै नमः तृप्तिरस्तु पूषमित्रो गोभिलः अश्वमित्राद् गोभिलादुपजायत तस्मै नमः तृप्तिरस्तु अश्वमित्रो गोभिलः वरुणमित्रो गोभिलादुपजायत तस्मै नमः तृप्तिरस्तु वरुणमित्रो गोभिलः मूलमित्राद् गोभिलादुपजायत तस्मै नमः तृप्तिरस्तु मूलमित्रो गोभिलः वत्समित्राद् गोभिलादुपजायत तस्मै नमः तृप्तिरस्तु गौल्गुलवीपुत्रो गोभिलः बृहद्वसोर्गोभिलात् पितृपजायत तस्मै नमस्तृप्तिरस्तु बृहद्वसुर्गोभिलः गोभिलादेवोपजायत तस्मै नमः तृप्तिरस्तु गोभिलः राधाच्च गौतमादुपजायत तस्मै नमः तृप्तिरस्तु राधो गौतमः समानं वरं समानं परिमित्यन्नं तर्पयेयुः अनन्तरं पितृतर्पणं प्राचीनावीति पितॄणां तृप्तिरस्तु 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 पितामहानां तृप्तिरस्तु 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 प्रपितामहानां तृप्तिरस्तु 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 मातॄणां तृप्तिरस्तु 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 मातामहानां तृप्तिरस्तु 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 प्रमातामहानां तृप्तिरस्तु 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 आचार्याणां तृप्तिरस्तु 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 प्राचार्याणां तृप्तिरस्तु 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 संहिताकार पदकार सूत्रकार ब्राह्मणकाराणां तृप्तिरस्तु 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 ब्राह्मणानामनपत्यानां तृप्तिरस्तु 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 ब्राह्मणीनाम् एकपत्नीनाम् अनपत्यानां तृप्तिरस्तु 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 सर्वेषां च ब्रह्मचारिणां तृप्तिरस्तु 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 ओं तत्सद्ब्रह्मार्पणमस्तु। श्रावणतर्पणं समाप्तम्। उपवीति आचम्य अनन्तरं पुनः पूजां कुर्यात्। संकल्पः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। प्राणायामः ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओं आपो ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्वरों ममोपात्त समस्तदुरित
क्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं प्रोष्ठपद्यां हस्तर्क्ष्ये देवर्षिपितृप्रीत्यर्थं पुनः पूजां करिष्ये इति संकल्प्य आवाहिताभ्यः सर्वाभ्यो देवर्षिपितृदेवताभ्यो नमः। आसनादि षोडशोपचारान् कृत्वा अर्चितप्रार्चतेति सामभिः ऋषिप्रदक्षिणनमस्कारान् कृत्वा ऋषीणामुद्वासनं विश्वामित्रादि सप्तऋषिभ्यो नमः यथास्थानमुद्वासयामि। एवं सर्वत्र प्राचीनावीति बस्वादिपितृभ्यो नमः यथास्थानमुद्वासयामि। उपवीति यज्ञोपवीतं गृहीत्वा ततः पांशुपिण्डानालोड्य न्यूनातिरिक्तान्यपरिस्फुटानि यानीह कर्माणि मया कृतानि तानीह सर्वाणि मम क्षमध्वं प्रयान्तु तुष्टाः पुनरागमाय इत्युक्त्वा अभवृतसामद्वयेन उदकसेचनं प्रोक्षणं स्नानं च कुर्यात्।